ॐ समाहारः साम्नां प्रतिपदमृचां धाम यजुषां लयः प्रत्युहानां लहरिविततेर्बोधजलधेः कथादर्पक्षुभ्यात् कथककुलकोलाहलभवं हरत्वन्तरध्वान्तं हयवदन रेषाहलहलः। ओम। अद्य संस्कृत दिवस समारोहः वर्तते। अत्र समारोहे ये विद्वांसः संस्कृतप्रेमिणः संस्कृतभाषिणः च अनुरागिणः वा समुपस्थिताः सन्ति, तेषां सर्वप्रथमम् अहम् अभिनन्दनं करोमि। तथा च ये श्रोतारः अनुजाः छात्राः वा उपस्थिताः सन्ति, प्रत्यक्ष वा प्रत्यक्षरूपेण सम्मिलिताः सन्ति, तेषां वर्धापनं करोमि। संस्कृतं संस्कारकृतं शुद्धरूपम् एका भाषा वर्तते। इयं भाषा देवभाषा कथ्यते। इयं भाषा सर्वदोषहीना वर्तते। अतएव मया उच्यते दोषहीना च या भाषा गुणसंयुता देवलोकेऽपि आख्याता सा भाषा संस्कृतोच्यते। संस्कृतं देवलोकोद्भूतम् एकं बौद्धिकं ज्ञानमयम् अमृतं वरदानं च वर्तते। संस्कृतं एका भाषा एव नास्ति, अपितु महत् औषधं वर्तते। अमृतेन शारीरिकम् अमरत्वं प्राप्यते। शरीरस्य अस्थायित्वं रोगहीनत्वं च अमृतेन क्रियते। किन्तु एतत् यत् संस्कृतं वर्तते, एतेन आत्मनः अपि अमरत्वं प्राप्यते। शरीरस्य अमरत्वं तु प्राप्यते एव, आत्मनः अपि अमरत्वं प्राप्यते। यतो हि संस्कृते आत्मनः अस्थायित्वस्य सर्वविध उपकारकं शांति सुखकारकं महद् औषधं निगदितं वर्तते। संस्कृते सर्वजीवोपकारकं लोकोपकारकं परम औषधं वर्तते। एतेन संस्कृतेन लोकः संस्कृतः भवति। लोकस्य संस्कारः संस्कृतेनैव क्रियते। संस्कार संपन्नः संसारः लोकः पूज्यते प्रार्थ्यते। संस्कार विहीनः संसारः लोकश्च निन्द्यते। अतः मया कथ्यते यत् संस्कृतो येन लोकोऽयम्, संस्कृतो येन लोकोऽयम्
तच्च संस्कुर्महे वयम्। येन अयं लोकः संस्कार संपन्नः, आचार संपन्नः, सर्वविध ज्ञान संपन्नः क्रियते तत् संस्कृतम् अस्माभिः सेवनीयम् पठनीयम्। संस्कृतं देवलोकात् आगतं वर्तते, देवलोके व्यवहृतं वर्तते, मुनिभिः ऋषिभिः साधुभिः परमात्मभिः च निगदितं वर्तते। सर्वे ऋषयः मुनयः संस्कृतेनैव संस्कारिताः आसन्। इदानीमपि ये संस्कृतज्ञाः सन्ति, ये संस्कृत अनुरागिणः सन्ति, संस्कृतभाषिणः सन्ति, ते आचारवन्तः, दोषहीनाः, सर्वगुणसम्पन्नाः, आत्मविकाररहिताः दृश्यन्ते। किन्तु ये संस्कृतविहीनाः सन्ति तेव आचारहीनाः सन्ति, अत्याचारिणः सन्ति। अतः संस्कृतस्य परिरक्षणं, संस्कृतस्य सेवनम् अस्माभिः करणीयं वर्तते। संस्कृतम् इदानीं प्रायः सर्वत्र पाठ्यते, किन्तु केचित् जनाः संस्कृतस्य महत्त्वं न जानन्ति। ते संस्कृतं निन्दन्ति, संस्कृतस्य निन्दां कुर्वन्ति। ये खलु जनाः संस्कृतस्य महत्त्वं जानन्ति ते संस्कृतस्य गुणगानं कुर्वन्ति। अद्य संस्कृतदिवसः वर्तते। सर्वत्र महाविद्यालये, विश्वविद्यालये, संस्कृतसंस्थाने च संस्कृतदिवसः आयोज्यते। इदानीं करोना रोगक्रान्तः संसारः वर्तते। तेन प्रायः महाविद्यालयः, विद्यालयाः, विश्वविद्यालयाश्च अवरुद्धाः सन्ति, तत्र अवकाशः वर्तते। एतस्मात् एव कारणात् अहं गृहतः एव संस्कृतदिवसः मया आयोज्यते। संस्कृतदिवसः सर्वैः विद्वद्भिः, संस्कृत अनुरागिभिः स्वस्वस्थाने एव आयोज्यते। मयापि गृहतः एव आयोज्यते। संस्कृते जन्न अस्ति तत्र कुत्रचित् न अस्ति, संस्कृते यदस्ति तदेव सर्वत्र अस्ति। संस्कृते चिकित्सा विज्ञानं, संस्कृते दर्शनं, संस्कृते शब्दभण्डारः, संस्कृते ज्ञानं विज्ञानं सर्वं वर्तते। विज्ञानं विस्तृत ज्ञानं, विविध ज्ञानं, विशुद्ध ज्ञानं कथ्यते। संस्कृतं लोकम् आचारवन्तं करोति। आचारहीनाः जनाः न पूज्यन्ते। कथ्यते च आचारहीनाः न पुनन्ति वेदाः। वेदाः अपि
आचारहीनं जनं न पवित्रं कर्तुं शक्नुवन्ति। वेदाः सर्वं पुनन्ति किंतु आचारहीनं न पुनन्ति। अतः आचारहीनाः वयं न भवेम। एतदर्थं संस्कृतम् अस्माभिः पठनीयम्। संस्कृतस्य विस्तृत संसारः वर्तते। अस्मिन् संस्कारे पराविद्या अपराविद्या अपि वर्तते। पराविद्या तु पठ्यते, अपराविद्या न पठ्यते। अस्मिन् संस्कृत संसारे मंत्र संसारः अपि वर्तते, यत् अदृश्य शक्ति वर्तते। अदृश्य शक्ति द्वारेण जनाः अलौकिक चमत्कारम् अपि कुर्वन्ति। तत् संपन्नं संस्कृतं वर्तते। संस्कृते गणितमपि वर्तते, संस्कृते साहित्यमपि वर्तते, संस्कृते व्याकरणमपि वर्तते। मया तु कथितं यदस्ति संस्कृते तदेव सर्वत्र अस्ति, यत् संस्कृते नास्ति तत् कुत्रचित् नास्ति। अतः संस्कृतस्य निंदा न करणीया। संस्कृतं प्रति अनुरागः करणीयः वर्तते। अनुरागिणः जनाः संस्कृतस्य महत्त्वं प्राप्तुं शक्नुवन्ति। संस्कृतस्य ये जनाः विद्वांसः सन्ति ते एव संस्कृतस्य महत्त्वं जानन्ति। संस्कृते प्रायः अनभिज्ञाः जनाः कथयन्ति यत् किमपि नास्ति संस्कृते। संस्कृतं तु मृतं भाषा वर्तते, संस्कृतं मृतं वर्तते। किन्तु मया कथ्यते यत् संस्कृतं मृतं न वर्तते, अपितु संस्कृतं अमृतं वर्तते। संस्कृतस्य महत् उपकारकं वर्तते। इदानीं काले तु विशेषेण संस्कृतस्य आवश्यकता वर्तते। अतः मया सरकारः अनुरुध्यते यत् संस्कृतस्य रक्षा करणीया सर्वकारेण, संस्कृतस्य प्रसारः करणीयः सर्वकारेण। संस्कृतस्य विहीनः, संस्कृतस्य विमुखः जनः किमपि कर्तुं न शक्यते। सर्वत्र रोगाक्रान्तः। इदानीं योगबलेन कोरोनाक्रांत संसारे स्व आत्मानं स्वशरीरं पोषयन्ति जनाः, पुष्टं कुर्वन्ति जनाः। योग विज्ञानं योग विद्यापि संस्कृते एव वर्तते। अतः संस्कृतस्य उपेक्षा न करणीया, संस्कृतस्य सर्वदा रक्षा करणीया। मया इदमपि कथ्यते यत् संस्कृतं तु महत् विज्ञानं वर्तते। यत्र विज्ञानम् इदानीम् अपि न गतं तत्र संस्कृतं गतं वर्तते। संस्कृतस्य महत्त्वं, संस्कृतस्य वैविध्यं विस्तृतं वर्तते, गुप्तं वर्तते। अत्र संस्कृते व्याकरण विद्या प्रारंभतः एव
आगता वर्तते। व्याकरणेन इदं संस्कृतं पूर्णतः संस्कारकृतं वर्तते। अनेनैव संस्कृतेन सर्वत्र संस्कार संपन्नः संसारः क्रियते। जन्मतः मरणपर्यन्तं ये संस्काराः सन्ति ते संस्कृत माध्यमेन क्रियन्ते। अस्माकं सौभाग्यं वर्तते यत् संस्कृतं भारतेव उपलब्धं वर्तते। इदानीं भारते यदि संस्कृतज्ञाः न भवेयुः तर्हि दुर्भाग्यम् अस्य संसारस्य। अतः भावनां वैविध्यं परित्यज्य संस्कृतं प्रति जागरूकाः भवेयुः इत्येव मया कथ्यते। यत् संस्कृतम् उपेक्षणीयं न वर्तते अपितु रक्षणीयं वर्तते, पठनीयं वर्तते। अतः संस्कृतस्य रक्षा कर्तव्या, संस्कृतस्य अभिरक्षा कर्तव्या, संस्कृतं प्रति अनुरागः करणीयः। संस्कृतं संस्कृतं लोके, संस्कृतं संस्कृतं लोके तेनैव परमा गतिः। यदि संस्कार संपन्नं किमपि वर्तते तर्हि संस्कृतमेव वर्तते। अनेनैव संस्कृतेन परमा गतिः प्राप्यते। अतः संस्कृतो येन लोकोऽयम्, अयं लोकः यदि संस्कार संपन्नः, यदि संस्कार सुरक्षितः वर्तते तर्हि संस्कृतेनैव वर्तते। संस्कृतविहीनः यदि संसारः भविष्यति तर्हि आचारहीनः, ज्ञानहीनः, सुबोधहीनः भविष्यति। अत्र नास्ति कश्चित् संदेहः। अतः आचारवन्तः जनाः भवेयुः, आचारहीनाः न भवेयुः। एतदर्थं संस्कृतं पठनीयम्। इतः परम् अल्पेनैव संस्कृतस्य महत्त्वं वर्णयता मया स्वविचारः अवरोध्यते। ओ